उद्भवस्य नरसिंहारामधेयस्य यजमानधर्मपत्न्यः श्रीलक्ष्मीनां यजमानस्य सह कुटुम्बानां यजमानस्य कुमारस्य बालाजी नामधेयस्य यजमानस्य धर्मपत्न्याः यजमानस्य पल्लवीनां यजमानस्य सायमयूखानां यजमानस्य सह कुटुम्बानां यजमानस्य श्री साईनाथदेवता सम्पूर्ण अनुग्रहबलप्रसाद सिद्ध्यर्थमस्य यजमान्यो यजमानस्य अस्य यजमान्यो यजमानस्य यजमानस्य आं नार्कलगोत्रोद्भवस्य सञ्जीवरेड्डिनामधेयस्य यजमानस्य धर्मपत्न्याः यजमानस्य यजमानस्य धर्मपत्न्याः वरलक्ष्मीनां यजमानस्य सह कुटुम्बानां यजमानस्य कुमारस्य यजमानस्य कुमारस्य साई वेङ्कटकृष्णारेड्डिनामधेयस्य यजमानस्य यजमानस्य पुत्रिका यजमानस्य गायत्रीनां यजमानस्य सह कुटुम्बानां यजमानस्य श्री साईनाथदेवता सम्पूर्ण अनुग्रहफलप्रसादचित्तमस्य यजमान्यो यजमानस्य ईश्वरवाकगोत्रोद्भवस्य श्रीकलानां यजमानस्य सह कुटुम्बानां सम्पूर्ण आरोग्यप्राप्त्यर्थमस्य यजमान्यो यजमानस्य चिन्तामणिगोत्रोद्भवस्य वंशीकृष्णारेड्डिनामधेयस्य मनुषारेड्डिनामधेयस्य यजमानस्य अनीश् कुमारेड्डिनामधेयस्य यजमानस्य सह कुटुम्बानां यजमानस्य सकलव्यापाराभुत्यर्थं यजमान संयो दाम्पत्यप्राप्त्यर्थं यजमान श्री साईनाथदेवतानुग्रहत्यर्थमस्य यजमान्यो यजमानस्य चिन्तामणिगोत्रोद्भवस्य विक्रमश्रीनिवासरेड्डिनामधेयस्य यजमानस्य श्रीतिरेड्डिनामधेयस्य श्री अన్వరెడ్డినామధేయస్య యజమానస్య సహ కుటుంబానాం యజమానస్య సంపూర్ణారోగ్యప్రాప్త్యర్థం యజమాన సకల వ్యాపారాభుత్యర్థమా సకల రుణబాధానవత్యర్థమస్య యజమాన్యో యజమానస్య ఈశ్వరపాలగోత్రోద్భవస్య యజమానస్య రాఘవరెడ్డినామధేయస్య యజమానస్య చందనానాం నైజమానస్య నైనికానాం నైజమానస్య సహ కుటుంబానాం యజమానస్య ఆయుష్యాభుత్యర్థం యజమానస్య ఈశ్వరపాలగోత్రోద్భవస్య శ్రీనివాసరెడ్డినామధేయస్య యజమానస్య ధర్మపత్న్యాः యజమానస్య సహ కుటుంబానామస్య యజమాన్యో యజమానస్య యజమానస్య పద్మహర్షిగోత్రోద్భవస్య శివరామకృష్ణామధేయస్య యజమానస్య ధర్మపత్న్యాः సత్యవాణీనాం యజమానస్య సహ కుటుంబానాం యజమానస్య హరిశ్రీనివాసనామధేయస్య యజమాన ధర్మపత్న్యాः యజమానస్య పుత్రికా యజమానస్య మహితాసాన్వీనాం యజమానస్య సహ కుటుంబానాం యజమానస్య వంశీకృష్ణనామధేయస్య యజమానస్య సహ కుటుంబానామస్య యజమాన్యో యజమానస్య ముగునాళగోత్రోద్భవస్య ఉదయ భాస్కరరావు నామధేయస్య యజమాన ధర్మపత్న్యాः సుబ్బమ్మనాం యజమానస్య సహ కుటుంబానామస్య యజమాన్యో యజమానస్య మార్కండేయగోత్రోద్భవస్య వీరనారాయణ నామధేయస్య శారదాదేవీనాం యజమానస్య వెంకటకోటేశ్వరరావు నామధేయస్య యజమానస్య ధర్మపత్న్యాः యజమానస్య సహ కుటుంబానాం వీరాంజనేయప్రసాద నామధేయస్య యజమానస్య ధర్మపత్న్యాः యజమానస్య సహ కుటుంబానాం యజమానస్య మార్కండేయగోత్రోద్భవస్య నాథవిలితానాం యజమానస్య సహ కుటుంబానాం సంపూర్ణాయుష్యాభూత్యర్థం యజమానస్య జనకరాళగోత్రోద్భవస్య సుజాతానాం యజమానస్య సహ కుటుంబానాం యజమానస్య కుమారస్య యజమానస్య లీలాకృష్ణప్రసాదామధేయస్య యజమాన ధర్మపత్న్యాः యజమానస్య సహ కుటుంబానాం వెంకటనాగార్జునానామధేయస్య యజమానస్య ధర్మపత్న్యాः యజమానస్య సహ కుటుంబానాం యజమానస్య వెంకటసుబ్బారానామధేయస్య జగన్మకల్యాణప్రాప్త్యర్థం యజమాన్యో యజమానస్య కోనోళగోత్రోద్భవస్య వెంకటరాజేష్నామధేయస్య యజమానస్య శీఘ్రమేవ కళ్యాణప్రాప్త్యర్థం యజమాన శ్రీ సాయినాథదేవతానుగ్రహత్యర్థం యజమాన్యో యజమానస్య రఘుకులగోత్రోద్భవస్య జగన్మోహన్ రావు నామధేయస్య యజమాన ధర్మపత్న్యాः విఘ్నేశ్వరీనాం యజమానస్య సంపూర్ణ శారీరక మానసిక ఆరోగ్యతాశత్యర్థం యజమానస్య హర్షసాయి నామధేయస్య యజమానస్య శీఘ్రమేవ ఉన్నత ఉద్యోగ ప్రాప్త్యర్థం యజమానస్య హారికాలక్ష్మీనాం యజమానస్య ఆచరిత ఉద్యోగేన ఉన్నతస్థాయి ప్రాప్త్యర్థం యజమాన్యో యజమానస్య శీఘ్రమే కళ్యాణ ప్రాప్త్యర్థం యజమానస్య మట్టునాళగోత్రోద్భవస్య వెంకటభూపతనాయుడు నామధేయస్య యజమానస్య విజయలక్ష్మీనాం యజమానస్య వెంకటసా సంజీవనాయుడు నామధేయస్య యజమానస్య సాయి ప్రియాంకానాం యజమానస్య సహకుటుంబానాం శీఘ్రమేవ సంతాన ప్రాప్త్యర్థేన యజమాన వంశాభివృత్యర్థం యజమాన్యో యజమానస్య పమిపళగోత్రోద్భవస్య శివరాం ప్రసాద నామధేయస్య విజయలక్ష్మీనాం యజమానస్య రోహిత్ నాగసాయి నామధేయస్య షణ్ముఖ సాయి ప్రియానాం యజమానస్య సహకుటుంబానాం సంపూర్ణాయుష్యాభివృత్యర్థం యస్య యజమాన్యో యజమానస్య యజమాన్యో యజమానస్య బలిసట్లగోత్రోద్భవస్య సుబ్రహ్మణ్యన్నామధేయస్య యజమాన ధర్మపత్న్యాः యజమానస్య సహకుటుంబానాం సతీష్ బాబు నామధేయస్య యజమానస్య ధర్మపత్న్యాः యజమానస్య సహకుటుంబానామస్య యజమాన్యో యజమానస్య పిప్పళ్ళగోత్రోద్భవస్య సామ్రాజ్యన్నాం యజమానస్య సహకుటుంబానాం సంపూర్ణాయుష్యాభూత్యర్థం యజమానస్య తాడిబళ్ళగోత్రోద్భవస్య కృష్ణబాలానామధేయస్య యజమానస్ సంపూర్ణారోగ్యప్రాప్త్యర్థేన యజమానస్ లక్ష్మీ శ్వాసానాం యజమానస్య సహకుటుంబానాం అస్య యజమాన్యో యజమానస్య ఆరికలగోత్రోద్భవస్య యజమానస్య భాస్కరెడ్డినామధేయస్య చంద్రావతీనాం యజమానస్య సవతేజారెడ్డినామధేయస్య యజమానస్య ఉన్నతోద్యోగప్రాప్త్యర్థేన అస్య యజమాన్యో యజమానస్య కౌంతేశగోత్రోద్భవస్య రజనీనాం యజమానస్య సంపూర్ణారోగ్యప్రాప్త్యర్థం యజమానస్య మనోభిష్టత్యర్థం యజమానస్య కుమారస్య జానకీ నివాసనామధేయస్య ఉన్నత ఉద్యోగప్రాప్త్యర్థేన హృదిక్సాయి నివాసనామధేయస్య శీఘ్రమేవ ఉన్నత విద్యాప్రాప్త్యర్థం యజమానస్య ముదనాళగోత్రోద్భవస్య శ్రీనివాసరావు నామధేయస్య రమాదేవీనాం యజమానస్య సాయి వెంకట్రావు నామధేయస్య విజయదుర్గానాం యజమానస్య రిషికారాయ నామధేయస్య యజమానస్య సహ కుటుంబానామస్య యజమాన్యో యజమానస్య రాగిపళ్ళగోత్రోద్భవస్య కృష్ణప్రసాద నామధేయస్య యజమానస్య ధర్మపత్న్యాः రమాదేవీనాం యజమానస్య पुत्रिकाद्वयाः यजमानस्य सकलमेव उद्योगप्राप्त्यर्थेन श्रीमान्यो यजमानस्य आर्कल्लगोत्रोद्भवस्य सञ्जीवरेड्डिनामधेयस्य वरलक्ष्मीनाम्नी साई वेङ्कटकृष्णारेड्डिनामधेयस्य गायत्रीदेवीनाम्नी यजमानस्य सह कुटुम्बानां यजमानस्य उत्तमलगोत्रोद्भवस्य श्रीनिवासरेड्डिनामधेयस्य कोटेश्वरीनाम्नी यजमानस्य बालशङ्करेड्डिनामधेयस्य शालिनीनाम्नी यजमानस्य सह कुटुम्बानां यजमानस्य सम्पूर्ण आयुष्याभिवृद्ध्यर्थं श्रीमान्यो यजमानस्य निम्मलगोत्रोद्भवस्य मोहनराव नामधेयस्य यजमानधर्मपत्न्याः लक्ष्मीनाम्नी यजमानस्य सह कुटुम्बानां यजमानस्य कुमारस्य भवन्साये नामधेयस्य यजमानस्य राघवेन्द्र नामधेयस्य यजमानस्य सह कुटुम्बानामस्य यजमान्यो यजमानस्य पमिपल्लगोत्रोद्भवस्य सुब्बदासनामधेयस्य यजमानस्य धर्मपत्न्याः यजमानस्य मालदीनाम्नी यजमानस्य सह कुटुम्बानां यजमानस्य कुमारस्य कार्तीकनामधेयस्य हिमबिन्दूनाम्नीम् अवनीनाम्नी यजमानस्य सह कुटुम्बानां यजमानस्य मनोज नामधेयस्य मीशानाम्नी यजमानस्य सम्पूर्णायुष्याभूत्यर्थं यजमान्यो यजमानस्य अस्य यजमान्यो यजमानस्य अस्य यजमान्यो यजमानस्य गर्भश्रीगोत्रोद्भवस्य नागेश्वर नामधेयस्य यजमानस्य धर्मपत्न्याः यजमानस्य शारदानां यजमानस्य तेजस्वरीनां यजमानस्य क्रमेव कल्याणप्राप्त्यर्थेन यजमानस्य गोपीचन्द्रनामधेयस्य सक्रमेव उद्योगप्राप्त्यर्थं यजमानस्य श्रीसालगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य यजमानस्य सह कुटुम्बानां यजमानस्य कुमारस्य यजमानस्य पुत्रिका यजमानस्य सह कुटुम्बानां यजमानस्य क्षेमास्थैर्या धैर्या विजयाभयायुः आरोग्यैश्वर्या भवत्यर्थं यजमानस्य रघुकुलगोत्रोद्भवस्य विजयलक्ष्मीनां यजमानस्य कुमारस्य रविशङ्करनामधेयस्य यजमानस्य आचरितव्यापाराभूत्यर्थं यजमानस्य धनकनकवस्तुवाहनष्टैश्वर्याभूत्यर्थं श्रीमान्यो यजमानस्य भारद्वाजसगोत्रोद्भवस्य इन्द्रानाम्नी यजमानस्य सम्पूर्णारोग्यप्राप्त्यर्थं यजमानस्य शिवराम नामधेयस्य अर्चनानाम्नी यजमानस्य श्रीश्चन्द्रनामधेयस्य अनीश्चन्द्रनामधेयस्य यजमानस्य सह कुटुम्बानां सम्पूर्णायुष्याभूत्यर्थं यजमान्यो यजमानस्य विपर्लगोत्रोद्भवस्य किशोरेड्डिनामधेयस्य विजयलक्ष्मीनां यजमानस्य सह कुटुम्बानां सम्पूर्णायुष्याभूत्यर्थं यजमानस्य सम्पूर्णारोग्यप्राप्त्यर्थं यजमान्यो यजमानस्य विनगलगोत्रोद्भवस्य अविनाशरेड्डिनामधेयस्य यजमानस्य धर्मपत्न्याः प्रगतीनां यजमानस्य योगेश्वरेड्डिनामधेयस्य यजमानस्य शीघ्रमेव विदेशी उद्योगप्राप्त्यर्थेन विदेशयानप्राप्त्यर्थं यजमान सम्पूर्ण आरोग्यप्राप्त्यर्थं यजमान्यो यजमानस्य कुण्डेट्लगोत्रोद्भवस्य धार्मिकेश्वरेड्डिनामधेयस्य ध्रुवतीनां यजमानस्य सह कुटुम्बानां यजमानस्य सुब्बारेड्डिनामधेयस्य वेङ्कटमणीनां यजमानस्य सह कुटुम्बानां सम्पूर्णायुष्याभूत्यर्थं यजमानस्य धार्मिकेश्वरेड्डिनामधेयस्य ध्रुवतीनाम्नी शीघ्रमेव सन्तानप्राप्त्यर्थेन सकल गर्भदोषपीडानिवारणार्थे यजमानस्य सह कुटुम्बानां यजमान्यो यजमानस्य गङ्गगोत्रोद्भवस्य चाणक्यनामधेयस्य पवित्राणां यजमानस्य कार्तिकेयनामधेयस्य यजमानस्य सह कुटुम्बानां सम्पूर्णायुष्याभूत्यर्थं यजमान्यो यजमानस्य बेडिपल्लगोत्रोद्भवस्य वेङ्कटरमेश्बाबुनामधेयस्य भुवनेश्वरीनां यजमानस्य वेङ्कटसाई भार्गवनामधेयस्य श्रीमेखलानां यजमानस्य सह कुटुम्बानां सम्पूर्णायुष्याभूत्यर्थं यजमानस्य क्रमेण सन्तानप्राप्त्यर्थं यजमान्यो यजमानस्य मामिडालगोत्रोद्भवस्य बालराजनामधेयस्य यजमानस्य वेङ्कटसन्तोषलक्ष्मी भवानीनां यजमानस्य गुहनेशनामधेयस्य जयांशु नामधेयस्य यजमानस्य सह कुटुम्बानां सम्पूर्ण आयुष्याभूत्यर्थमस्य यजमान्यो यजमानस्य रत्नपालगोत्रोद्भवस्य वेङ्कटरामचन्द्रारेड्डिनामधेयस्य मुक्तावेदानां यजमानस्य सह कुटुम्बानां यजमानस्य कलेपालगोत्रोद्भवस्य अमरेड्डिनामधेयस्य लक्ष्मीप्रसन्ननां यजमानस्य अक्षतानां यजमानस्य सह कुटुम्बानां यजमानस्य मधुपोलगोत्रोद्भवस्य श्रीनिवासरेड्डिनामधेयस्य महितानां यजमानस्य केतन्मयन्नामधेयस्य यजमानस्य सह कुटुम्बानामस्य यजमान्यो यजमानस्य रत्नपालगोत्रोद्भवस्य वल्लीनां यजमानस्य रत्नपालगोत्रोद्भवस्य यजमानस्य विजयलक्ष्मीनां यजमानस्य सह कुटुम्बानां यजमानस्य ताराणां यजमानस्य सह कुटुम्बानां यजमान्यो यजमानस्य पयबलगोत्रोद्भवस्य धीरस्साय नामधेयस्य यजमानः समस्तविद्याप्राप्त्यर्थं मानसानां यजमानः समस्तविद्याप्राप्त्यर्थं अस्मोर्लगोत्रोद्भवस्य धर्मपत्न्याः प्रमीलानां यजमानस्य सह कुटुम्बानां सम्पूर्णायुष्याभूत्यर्थं यजमान्यो यजमानस्य पयबलगोत्रोद्भव यजमानस्य पस्पनोलगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य दिव्यभारतीनां यजमानस्य चत्वीर्नामधेयस्य दोयल श्रीनिधिनामधेयस्य यजमानस्य सम्पूर्णायुष्याभूत्यर्थं यजमानस्य पस्पनोर्लगोत्रोद्भवस्य नरेन्द्रनामधेयस्य दुर्गा सगुणकुमारीनां यजमानस्य रसिज्ञानाम्नीं देवांश नामधेयस्य यजमानस्य सह कुटुम्बानां सम्पूर्णायुष्याभिवृद्ध्यर्थं यजमानस्य पस्पनोर्लगोत्रोद्भवस्य नवीन कुमार नामधेयस्य काव्यानाम्नीं यजमानस्य लेक्षु आव्यान् नामधेयस्य यजमानस्य सह कुटुम्बानां यजमानस्य सम्पूर्णायुष्याभूत्यर्थं अस्य यजमान्यो यजमानस्य पत्तनोलगोत्रोद्भवस्य शिवनागेश्वर नामधेयस्य गौरीनां यजमानस्य सह कुटुम्बानां यजमानस्य कुमारस्य। वेङ्कटरवतेज नामधेयस्य शीघ्रमेव कल्याणप्राप्त्यर्थेन यजमानस्य इष्टकाम्यार्थसिद्ध्यर्थमस्य यजमान्यो यजमानस्य जनकनोलगोत्रोद्भवस्य पाण्डुरङ्गाराव नामधेयस्य राजेश्वरीनां यजमानस्य आर्याणां यजमानस्य आश्रितानां यजमानस्य सम्पूर्ण आरोग्यप्राप्त्यर्थमस्य यजमान्यो यजमानस्य विश्वामित्रगोत्रोद्भवस्य श्रीनिवासप्रसादनामधेयस्य पद्मावतीनां यजमानस्य वेङ्कटसाई पवन्नामधेयस्य श्रीनिजानां यजमानस्य मेघनासान्वीनां यजमानस्य सह कुटुम्बानां यजमानस्य वेङ्कटसाई विजयनामधेयस्य गायत्रीनां यजमानस्य सह कुटुम्बानामस्य यजमान्यो यजमानस्य भारद्वाजगोत्रोद्भवस्य सुब्रह्मण्यनामधेयस्य अनितानां यजमानस्य सह कुटुम्बानां यजमानस्य सम्पूर्णायुष्याभुत्यर्थमस्य यजमान्यो यजमानस्य कोविलसिरिगोत्रोद्भवस्य चैतन्यकुमारनामधेयस्य राधामणि महालक्ष्मीनां यजमानस्य महाश्विन्नामधेयस्य जयेन्द्रनरसिंहनामधेयस्य यजमानस्य सह कुटुम्बानामस्य यजमान्यो यजमानस्य कौण्डिन्यगोत्रोद्भवस्य इन्दिरानां यजमानस्य वेङ्कटेशनामधेयस्य यजमानस्य कर्मकल्याणप्राप्त्यर्थं योगेश नामधेयस्य यजमानस्य सह कुटुम्बानां यजमानस्य भारद्वाजसगोत्रोद्भवस्य सूर्यनारायणकुमार नामधेयस्य लक्ष्मीनां यजमानस्य सह कुटुम्बानां यजमानस्य कृष्णचैतन्यशर्मनामधेयस्य यजमानस्य यशवन्त शर्मनामधेयस्य यजमानस्य मञ्जूषानां यजमानस्य अधीरानां यजमानस्य सह कुटुम्बानां सुब्रह्मण्यनामधेयस्य यजमानस्य वेङ्कटरमणानामधेयस्य यजमानस्य सुधेष्णानां यजमानस्य मौक्तिकानां यजमानस्य सह कुटुम्बानां यस्य यजमान्यो यजमानस्य गोगुनोलगोत्रोद्भवस्य मञ्जुलानां यजमानस्य सम्पूर्ण आरोग्यप्राप्त्यर्थं यजमानस्य यजमानस्य कौशिक नामधेयस्य उन्नतोद्योगप्राप्त्यर्थेन यजमानस्य रोहित नामधेयस्य यजमानस्य मनोभीष्टसिद्धमस्य यजमान्यो यजमानस्य मुनिकट्लगोत्रोद्भवस्य वेङ्कटेश्वर सत्यनारायण नामधेयस्य देवीसुधानां यजमानस्य अदितीनां यजमानस्य पुत्रिका अदितीनां यजमान समस्तविद्याप्राप्त्यर्थेन सम्पूर्ण यजमानस्य बालकोटेश्वर नामधेयस्य लक्ष्मी साम्राज्यन्नां यजमानस्य कुमारस्य वेङ्कटसवरङ्गाराव नामधेयस्य यामिनीनां यजमानस्य सह कुटुम्बानां वेङ्कटहिरेण् नामधेयस्य यजमानस्य सह कुटुम्बानामस्य यजमान्यो यजमानस्य कोडिगोत्रोद्भवस्य विष्णुवर्धन रेड्डि नामधेयस्य श्रीदिव्यामाधुरीनां यजमानस्य सह कुटुम्बानां सकलमेव सन्तानप्राप्त्यर्थेन यजमानस्य अन्योन्यदाम्पत्यप्राप्त्यर्थमस्य यजमान्यो यजमानस्य पयबलगोत्रोद्भवस्य शिवशङ्करनामधेयस्य कृष्णकीर्तीनां यजमानस्य हेमवीरवेङ्कटसायशक्तिरुद्रांशनामधेयस्य गुणेशनामधेयस्य यजमानस्य सह कुटुम्बानां यजमानस्य पयबलगोत्रोद्भवस्य रमेशनामधेयस्य रमादेवीनां यजमानस्य सुधाकरबाबुनामधेयस्य प्रसन्नानां यजमानस्य कामिकानां यजमानस्य सह कुटुम्बानां यजमानस्य पगिडिपल्लगोत्रोद्भवस्य तिरुपतय्यनामधेयस्य विमलम्मनां यजमानस्य पोलारावनामधेयस्य भारतीनां यजमानस्य सह कुटुम्बानां नागज्योतीनां यजमानस्य साई कार्तीक नामधेयस्य अन्नपूर्णनामधेयस्य यजमानस्य सह कुटुम्बानामस्य यजमान्यो यजमानस्य जनकनालगोत्रोद्भवस्य शिवरामकृष्णनामधेयस्य सीतानागस्वर्णलतानां यजमानस्य हेमवर्धन्नामधेयस्य शरण्यानां यजमानस्य सह कुटुम्बानां यजमानस्य परिकटगोत्रोद्भवस्य कृष्णानामधेयस्य रुक्मिणीनां यजमानस्य नेहानां नें सात्विकनामधेयस्य यजमानस्य सह कुटुम्बानां यजमानस्य कोनोलगोत्रोद्भवस्य सुब्रह्मणां यजमानस्य सह कुटुम्बानां यजमानस्य कुमारस्य गोपीनामधेयस्य यजमानस्य धर्मपत्न्याः यजमानस्य सह कुटुम्बानां यजमानस्य वेङ्कटेश्वरनामधेयस्य यजमानस्य धर्मपत्न्याः यजमानस्य सह कुटुम्बानां यजमानस्य वस्त्रकुलगोत्रोद्भवस्य मोहनरत्नकुमारनामधेयस्य हेमलतानां यजमानस्य मोहित वेङ्कटशिवसायी नामधेयस्य तनुश्रीलक्ष्मीनां यजमानस्य सह कुटुम्बानां सम्पूर्ण आयुष्याभुत्यर्थं यजमानस्य काश्यपसगोत्रोद्भवस्य रमाकुमारीनां यजमानस्य सह कुटुम्बानां यजमानस्य विप्पल्लगोत्रोद्भवस्य पार्थसारथिनामधेयस्य गङ्गाविजयलक्ष्मीनां यजमानस्य श्यामलकिशोरनामधेयस्य डूण्डी फणिवैष्णव नामधेयस्य सम्पूर्णायुष्याभूत्यर्थमस्य यजमान्य विनोलगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य रजनीनां यजमानस्य मल्लिकासायश्रीनां यजमानस्य आकाङ्क्षानामधेयस्य यजमानस्य सह कुटुम्बानां सम्पूर्णायुष्याभूत्यर्थं यजमान सकलव्यापाराभूत्यर्थं यजमानस्य परसागोत्रोद्भवस्य रत्नस्वरूपनामधेयस्य यजमानस्य सह कुटुम्बानां सम्पूर्णायुष्याभूत्यर्थं यजमानस्य कौण्डिन्यसगोत्रोद्भवस्य सुधेश्वस्वरूपनामधेयस्य यजमानस्य रमादेवीनां यजमानस्य सम्पूर्णायुष्याभूत्यर्थं यजमानस्य साईनाथदेवतानुग्रहार्थं यजमानस्य भास्वन्त ब्रह्मर्षिगोत्रोद्भवस्य बालगङ्गाधरनामधेयस्य यजमानस्य धर्मपत्न्याः पद्मावतीनां यजमानस्य मणिकण्ठशरत्कुमारनामधेयस्य यामिनीनां यजमानस्य लक्ष्ययोगाध्यानामधेयस्य यजमानस्य सम्पूर्णायुष्याभूत्यर्थं यजमानस्य आचरित उद्योगमृतस्थाये प्राप्त्यर्थं यजमानस्य सनकसनन्दनगोत्रोद्भवस्य राजलक्ष्मीनां यजमानस्य सह कुटुम्बानां साई श्रीनिवासनामधेयस्य यजमानस्य शशिकलानाम्नीं महावीर्नामधेयस्य महतीप्रियानाम्नीं यजमानस्य सह कुटुम्बानां यजमानस्य आत्रेयसगोत्रोद्भवस्य वेङ्कटरमणमूर्तिनामधेयस्य शान्तीनाम्नीं यजमानस्य सम्पूर्णायुष्याभूत्यर्थं यजमानस्य अद्दङ्कगोत्रोद्भवस्य नरसिंहारामधेयस्य विजयलक्ष्मीनाम्नीं यजमानस्य श्रीनिवासनामधेयस्य किरण्नामधेयस्य यजमानस्य कवितानाम्नीं यजमानस्य मोक्षज्ञनामधेयस्य यजमानस्य सम्पूर्णायुष्याभूत्यर्थं यजमानस्य जनकनाळगोत्रोद्भवस्य तुलसी प्रसन्ननाम्नीं यजमानस्य भक्तिज्ञानवैराग्यप्राप्त्यर्थं यजमान सम्पूर्ण आयुष्य आरोग्यप्राप्त्यर्थमस्य यजमान्यो यजमानस्य माधव महर्षिगोत्रोद्भवस्य रामसहस्रनामधेयस्य यजमानस्य भिक्षावतीनाम्नीं यजमानस्य कामेश्वरनामधेयस्य यजमानस्य राधिकानाम्नीं यजमान श्रीनिवासनामधेयस्य उमादेवीनाम्नीं यजमानस्य सहकुटुम्बानां यजमानस्य मार्कण्डेयगोत्रोद्भवस्य भास्करप्रसादनामधेयस्य शालिनीनाम्नीं वीणामाधुरीनाम्नीं मोक्षनारायणनामधेयस्य यजमानस्य सहकुटुम्बानां यजमानस्य पौलुषऋषिगोत्रोद्भवस्य रमेशनामधेयस्य भारतीनाम्नीं यजमानस्य उज्ज्वलभानुनामधेयस्य यजमानस्य सहकुटुम्बानां यजमानस्य गृहमेव कल्याणप्राप्त्यर्थमस्य यजमान्यो यजमानस्य कुमरशट्लगोत्रोद्भवस्य वेङ्कटगोपालरावनामधेयस्य यजमानस्य वेङ्कटसुगुणानां यजमानस्य श्रीरङ्गनाथनामधेयस्य यजमानस्य ज्ञानदुर्गानागज्योतीनां यजमानस्य गृहमेव सन्तानप्राप्त्यर्थेन यजमानस्य रङ्गप्रवीण्नामधेयस्य साई अखिलनामधेयस्य यजमानस्य सहकुटुम्बानां यजमानस्य सम्पूर्णायुष्याभुत्यर्थं सर्वेषां भक्तजनानां च सम्पूर्ण आयुष्य आरोग्य ऐश्वर्याभुत्यर्थं यजमानस्य जन्मलग्नवशात् जन्मराशिवशात् नामलग्नवशात् नामराशिवशात् नक्षत्रलग्नवशात् नक्षत्रराशिवशात् ये ग्रहाः अरिष्टस्थानेषु स्थिताः स्थैस्तैः क्रियमाणा करिष्यमाणा वर्तमाना वर्तिष्यमाणा सूचिता भाविता आगामिता परारब्धा जनिता सकलकर्मदोषपीडापरिहारार्थे यजमान सम्पूर्णायुष्याभुत्यर्थं यजमानस्य सङ्कल्पित सकलकार्येण सर्वदा दिग्विजयफलप्रसाद्यर्थं यजमानस्य शिरडी साईनाथदेवता सम्पूर्ण अनुग्रहेण यजमानस्य आचरित वृत्ति विद्या उद्योग व्यापार व्यवहारेण सर्वदा दिग्विजयफलप्रसाद्यर्थं यजमानस्य गृहेण सकल शुभ परंपराभवित्यर्थं कल्याण परंपराभवित्यर्थेन शिरडी साईनाथ देवता संपूर्ण अनुग्रह फल प्रसाद्यर्थे गुरुपौर्णिमा महोत्सव संदर्भेन शिरडी साईनाथ देवता अनुग्रहेण यथाशक्ति प्रातःकाले समयेन अन्योन सहायेन ब्राह्मणमुखेन एकादशवाराभिषेकपूर्वक यथाशक्ति पत्री पुष्पपूजां च करिष्ये।